अथ सप्तमोऽध्यायः। ब्रह्मोवाच यत्रोद्यतः क्षितिललोद्धरणाय बिभ्रत् क्रौडीं तनुं सकलयज्ञमयीमनन्तः अन्तर्महार्णव उपागतमादिदैत्यं तं दंष्ट्रयाद्रिमिव वज्रधरो ददार। जातो रुचिरजनयत् सुयमांसु यज्ञ आकोतिसूनुरमरानथ दक्षिणायां लोकत्रयस्य महति महरद् यथार्तिं स्वायम्भुवेन मनुना हरिरित्यनुक्तः। यज्ञे च कर्दमगृहे द्विजदेवहूत्यां स्त्रीभिः समं नवभिरात्मगतिं स्वमात्रे ऊचेयात्मशमलं गुणसङ्गपङ्कमस्मिन् विधूय कपिलस्य गतिं प्रपेदे। अत्रेरपत्यमभिकाङ्क्षत आह तुष्टो दत्तो मयाहमिति यद्भगवान् स दत्तः यत्पादपङ्कजपरागपवित्रदेह योगर्धिमा पुरुभयीं यदुहैहयाद्याः तप्तं तपो विविधलोकशिश्रिक्षयामे आदौ सनात्स्वतपसः स चतुः सनोऽभूत् प्राक्कल्पसम्प्लवविनष्टमिहात्मतत्त्वं सम्यग्जगादमुनयो यदचक्षतात्मन् धर्मस्य दक्षदुहितर्यजनिष्ठमूर्त्यां नारायणो नर इति स्वतपः प्रभावः दृष्ट्वात्मनो भगवतो नियमावलोपं देव्यस्त्वनङ्गपृतना घटितुं न शेकुः। कामं दहन्ति कृतिनो ननु रोषदृष्ट्या रोषं दहन्तमुतते न दहन्त्यसह्यं सोऽयं यदत्नरमलं प्रविशन् बिभेति कामः कथं नु पुनरस्य मनः श्रयेत। विद्धः सपत्न्योदितपत्रिभिरन्ति राज्ञो बालोऽपि सन्नुपगतस्तपसेवनानि तस्मा अदाध्रुवगतिं गृणते प्रसन्नो दिव्याः स्तुवन्ति मुनयो यदुपर्यधस्तात् यद्वेनमुत्पथगतं द्विजवाक्यवज्र विप्लुष्टपौरशभगं निरये पतन्तं त्रात्वार्थितो जगति पुत्रपदं च लेभे दुग्धावसोनिवसुधा सकलानि येन नाभिरसा वृषभ आस तु देवि सूनुर्यो वै चचार समदृग् जडयोगचर्यां यत्पारमहंस्यमृषयः पदमामनन्ति स्वस्थः प्रशान्तकर्णः परिमुक्तसङ्गः सत्रे ममास भगवान् हयशीरशाथो साक्षात् स यज्ञपुरुषस्तपनीयवर्णः छन्दोमयो मखमयोऽखिलदेवतात्मा वाचो बभूवु रुषतीः श्वसतोऽस्य नस्तः मत्स्यो युगान्तसमये मनुनोपलब्धः श्रोणीमयो निखिलजीवनिकायकेतः विस्रंसितानुरुभये सलिले मुखान्मे आदाय तत्र विजहारः वेदमार्गान् क्षीरोदधावमरदानवयूथपानाम् उन्मत्नताममृतलब्धय आदिदेवः पृष्ठेन कच्छपवपुर्विदधार गोत्रं निद्राक्षणोद्रिपरिवर्तकशाणकण्डूः त्रैविष्टपौरुभयः सनृसिंहरूपं कृत्वा भ्रमद्भ्रुकुटिदंष्ट्रकरालवक्त्रं दैत्येन्द्रमाशु गदयाभिपतन्तमारा दूरौ निपात्य विददार नखैः स्फुरन्तम् अन्तः सरस्युरुबलेन पदे गृहीतो ग्राहेण यूथपतिरम्बुजहस्त आर्तः आहेदमादिपुरुषाखिललोकनाथ तीर्थश्रवः श्रवणमङ्गलनामधेय श्रुत्वा हरिस्तमरणार्थिनमप्रमेयश्चक्रायुधः पदगराजभुजादिरूढः चक्रेण नक्रवदनं विनिपाट्य तस्माद् धस्ते प्रगृह्य भगवान् कृपयोज्जहार ज्यायान् गुणैरवरजोऽप्यदितेः सुतानां लोकान् विचक्रम इमान् यदथादियज्ञः क्ष्मां वामनेन जगृहे त्रिपदच्छलेन याञ्चामृते पथि चरन् प्रभुभिर्न चाल्यः नार्थो बलेरयमुरुक्रमपादशौच मापः शिखाधृतवतो विबुधाधिपत्यं यो वै प्रतिश्रुतमृतेन चिकीर्षदन्यद् आत्मानमङ्गशिरसा हरयेऽभिमेने तुभ्यं च नारदभृशं भगवान् विवृद्ध भावेन साधु परितुष्ट उवाच योगं ज्ञानं च भागवतात्मसतत्त्वदीपं यद्वासुदेवशरणा विदुरं च सैव चक्रं च दिक्ष्वविहतं दशसु स्वतेजो मन्वन्तरेषु मनुवंशधरो बिभर्ति दुष्टेषु राजशुर्दमं व्यदधात् स्वकीर्तिं सत्ये त्रिपृष्ठ उशतीं प्रथयश्चरित्रैः धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिर्नाम्ना नृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृतायुरवावरुन्ध आयुश्च वेदमनुशास्त्रवतीर्य लोके क्षत्रं क्षयाय विधिनोपभृतं महात्मा ब्रह्मद्रुगुज्जितपतं नरकार्तिलिप्सु उद्धन्त्य साववनिकण्टकमुग्रवीर्य स्त्रीसप्तकृत्व उरुधार परश्वधेन अस्मत्प्रसादसुमुखः कलया कलेश इक्ष्वाकुवंश अवतीर्य गुरोर्निर्देशे तिष्ठन् वनं सदयितानुज आविवेश यस्मिन् विरुध्य दशकन्धर आर्थिमार्च्छत् यस्मा अदादुदधिरूढभयाङ्गवेपो मार्गं सपद्यरिपुरं हरवद्दि दक्षोः दूरे सुरिन्मथितरोष सुषोणदृष्ट्या तातप्यमानमकरो रगनक्रचक्रः वक्षस्थलस्पर्शरुग्णमहेन्द्रवाह दन्तैर्विडम्बितककुब्जुष ऊढहासं सद्यो सुभिः सह विनेशति दारहर्तुर्विस्फूर्जितैर्धनुष उच्चरतोऽधिसैन्ये भूमेः सुरेतरवरूथविमर्दितायाः क्लेशव्ययाय कलया सितकृष्णकेशः जातः करिष्यति जनानुपलक्ष्य मार्गः कर्माणि चात्ममहिनोपनिबन्धनानि
तोकेन जीवहरणं यदुलूकिकाया स्त्रैमासिकस्य च पदाशकटोपवृत्तः यद्रिङ्गतान्तर्गतेन दिविस्पृशोर्वा उन्मूलनं त्वितरथार्जुनयोर्न भाव्यं यद्वै व्रजे व्रजपशून् विशतोऽयपीथान् पालास्त्वजीव यदनुग्रह दृष्टिवृष्ट्या तच्छुद्धयेति विषवीर्यविलोलजिह्व मुच्चाटयिष्य दुर्गं विहरन् विधिन्यां तत्कर्म दिव्यमिव यन्निश निःशयानं दावाग्निना शुचिवने परिदह्यमाने उन्निष्यति व्रजमतोपसितान्तकालं नेत्रे पिधाय सबलो न दिगम्य वीर्यः गृह्णेत यद्यदुपपन्तमपुष्य माता शुल्भं सुतस्य न तु तत्पदमुष्यमाति यज्जृम्भतोऽस्य वदने भुवनानि गोपी संवेक्ष्य शङ्कितमनाः प्रतिबोधितासीत् नन्दं च मोक्षति भयाद्वरुणस्य पाशात् गोपान् बिलेषु पिहितान् मयसूनुना च अन्यापृतं निशशयानमतिश्रमेण लोकं विकुण्ठमुपनेष्यति गोकुलं स्म गोपैर्मखे प्रतिहते व्रजविप्लवाय देवेऽभिवर्षति पशून् कृपया रिरक्षुः धर्थोच्छिलेन्द्रमिव सप्तदिनानि सप्त वर्षो महिद्रमघनैककरे सलीलं क्रीडन् वने निशनिशा कररश्मि गौर्यां रासोन्मुखः कलपदायतमूर्छितेन उद्दीपितस्मररुजां व्रजभृद्वधूनां हर्तुर्हरिष्यति शिरो धनदानुगस्य ये च प्रलम्बखर दर्दुरकेशरिष्ट मल्ले भकंस यवनाः कुजपौण्ड्रकाद्याः अन्ये च शाल्पकपि बल्वलदन्तवक्त्र सप्तोक्षशम्बर विदुरथरुक्मिमुख्याः ये वामृधे समितिशालिन आत्तचापाः काम्बोजमत्स्य कुरकैकयसृञ्जयाद्याः यास्यन्त्यदर्शनमलं बलपार्थभीम व्याझाव्ययेन हरिणा निलयं तदीयं कालेन मीलत धिया मोमृश्य नृणां स्तोकायुषां स्वनिगमो बतब्दूरपारः आविर्हितस्त्वनुयुगं सहि सत्यवत्यां वेदद्रुमं विटपशो विभजिष्यति स्म देवद्युषां निगमवर्त्मनि निष्ठितानां पूर्भिर्मयेन विहिताभिरदृश्यतोर्भिः लोकान् घ्नतां मतिविमोहमतिप्रलोभं वेषं विधाय बहुभाष्यत औपधर्म्यं ह्यर्ह्यालयेष्वपि सतां न हरे कथाशुः पाखण्डिनो द्विजजना वृषला नृदेवाः स्वाहा स्वधा वषडिति स्म गिरो न यत्र शास्ता भविष्यति कलेर्भगवान् युगान्ते सर्गे तपोहमृषया नवये प्रजेशाः स्थाने च धर्ममखमन् वमरावनीशाः अन्ते तु धर्म हरमन्युवशासुराद्या माया विभूतय इमाः पुरुषक्तिभाजः विष्णोर्नुवीर्यगणनां कतमोर्हतीह यः पार्थिवान्यपि कविर्विममे रजांसि तस्कम्बयः स्वरं हसास्खलतां त्रिपृष्ठं यस्मात् साम्य सदना दुरुकम्पयानं नान्तं विदाम्यहममि मुनयोग्रजास्ते मायाबलस्य पुरुषस्य कुतो परे ये गायन् गुणान् दशशतानन आदिदेवः शेषोऽधुनापि समवस्यति नास्य पारं येषां स एव भगवान् दयेदनन्तः सर्वात्मनाश्रितपदो यदि निर्व्यलीकं ये दुस्तरामतितरन्ति च देवमायां नैषां ममाहमिति धी स्वशृगालभक्षे वेदाहमङ्गपरमस्य हि योगमायां यूयं भवश्च भगवानथ दैत्यवर्यः पत्नी मनोः स च मनुश्च तद आत्मजाश्च प्राचीन बर्हिर्विभुरङ्ग उत ध्रुवश्च इक्ष्वाकुरैलमुचुकुन्द विदेहगाधि रघ्वम्बरीश सगरा गयनाहुषाद्याः मान्धात्रलर्क शतधन्वनुरन्ति देवा देवव्रतो बलिरमूर्तरयो दिलीपः सौभर्यतुङ्कशिबिदेवलपिप्पलाद सारस्वतोऽधवपरा शरभूरिषेणाः येन्ये विभीषण हनु मधुपेन्द्रदत्त पार्थार्ष्टिषेण विदुरश्रुतदेववर्याः ते वै विदन्तति तरन्ति च देवमायां स्त्रीशूद्रहोणशबरा अपि पापजीवाः यद्यद्भुतक्रमणपरायणशीलशिक्षा स्त्रियग्जना अपि किमु श्रुतधारणाये शश्वत्प्रशान्तमभयं प्रतिबोधमात्रं शुद्धं समं सदसतः परमात्मतत्त्वं शब्दो न यत्र पुरुकारकवान् क्रियार्थो माया परैत्यभिमुखे च विलज्जमाना तद्वै पदं भगवतः परमस्य पुंसो ब्रह्मेति यद् विदुरजस्रमुखं विशोकं सध्रं नियमयतयो यमकर्तहेतिं जयुस्वराडिव निपा नखनित्रमिन्द्रः स श्रेयसामपि विभुर्भगवान् यतोऽस्य भावस्वभावविहितस्य सतः प्रसिद्धिः देहे स्वधातुविगमेनु विशीर्यमाणे व्योमेव तत्र पुरुषो न विशीर्यतेजः सोऽयं तेभितस्तात् भगवान् विश्वभावनः समासेन हरिर्नान्यद् अन्यस्मात् सदसच्च यत् इदं भागवतं नाम यन्मे भगवतोदितं संग्रहोऽयं विभूतीनां त्वमेतद् विपुलीकुरु यथा हरौ भगवति नृणां भक्तिर्भविष्यति सर्वात्मन्यखिलाधारे इति संकल्प्य वर्णय।
मायां वर्णयतो मुष्य ईश्वरस्य अनुमोदतः शृण्वतः श्रद्धया नित्यं माययात्मानमुह्यति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 2. स्कन्धे ब्रह्मनारदसंवादे 7. अध्यायः। श्रीकृष्णार्पणमस्तु।